आज्यं सुराणामाहार आज्यं यज्ञ प्रतिष्ठितम् आज्यं पवित्रं परमं स्नानार्थं प्रतिवेदं स्वर्णगौरीं कृतस्नानं समर्पयामि। सर्वौषधि समुत्पन्नं पूयुषदृशं मतं दानार्थं प्रेक्षामि। गृह्यतां परमेश्वरि स्वर्णगौरीं वधुस्नानं समर्पयामि। इक्षुदण्डसमर्पितं सिग्नद्राशुभशर्करे मया दत्तं स्नानार्थं प्रतिवेदं स्वर्णगौरीं शर्करा स्नानं समर्पयामि। गङ्गा सरस्वती देव कावेरी नर्मदा जले स्थापिता मया देवी तथा शान्तिं कुरुष्व मे। स्वर्णगौरीं मा शुद्धोदकस्नानं समर्पयामि। ॐ आपो इष्टामयो। आपो जनयिता महाभिषेकस्नानं समर्पयामि। ॐ सर्वभूषादिके सौम्ये लोकलज्जा निवारिणि मयोत्पादितं वाससि प्रतिपितां स्वर्णगौरीं वस्त्रैकं समर्पयामि। नवरत्नादिभिर्बद्धां स्वर्णेन तन्तुभिः निर्मदा कञ्चुकै भक्त्याग्रहाण परमेश्वरी स्वर्णगौरीं मा कञ्चुकीं समर्पयामि। माङ्गल्यं तन्तुमणिभिर्मुक्ताफलविराजितं कण्ठस्य भूषणार्थाय प्रीत्यर्थं प्रतिगीतां स्वर्णगौरीं मा कण्ठसूत्रं समर्पयामि। पट्टसूत्रभवं दिव्यं स्वर्णपूर्णाकलयितं बहुमङ्गल्यावृद्ध्यर्थं कण्ठसूत्रं ददामि। स्वर्णगौरीं मा पट्टसूत्रं समर्पयामि। काचस्य निर्मितं दिव्यं कङ्कणं च सुरेश्वरी हस्तालङ्करणार्थाय कङ्कणं प्रतिगीतां स्वर्णगौरीं मा कङ्कणं समर्पयामि। ॐ रत्नमुक्तस्वर्णादि रचितानि सुरेश्वरी भूषणानि प्रदास्यामि। स्वर्णगौरी नमस्ते। स्वर्णगौरी मा नानाभरणानि समर्पयामि। कालपत्रं मया देवी नानाभरणसौपाढ्य नानारत्नभूषोभितं अर्पितं च मया देवी तालपत्रं मृदगीयतां स्वर्णगौरी मा तालपत्रं समर्पयामि। कर्पूरकुङ्कुमे रिक्तं हरिद्रादि समन्वितं कस्तूर्यादि समायुक्तं चन्दनं प्रतिगीयतां स्वर्णगौरी नमः। गन्धं गन्धं समर्पयामि। नानासुगन्धिकं द्रव्यं चूर्णीकृत्य प्रयत्नदा ददामि ते महादेवी प्रीत्यर्थं प्रतिगीतां स्वर्णगौरी नमः। नानापरिमळद्रव्याणि समर्पयामि। हरिद्रा सुवर्णाभ्यां सर्वसौभाग्यदायिनी सर्वालङ्करणं मुख्यं पार्वती प्रतिगीतां स्वर्णगौरी नमः। हरिद्रां समर्पयामि। हरिद्राचूर्णसंयुक्तं कुङ्कुमं कामदायकं हस्ताङ्करणार्थाय भवानी प्रतिगीतां स्वर्णगौरी नमः। कुङ्कुमं समर्पयामि। उदितारणसङ्काशं जपाकुसुमसन्निभं सीमन्तभूषणार्थाय सिन्दूरं प्रतिगीतां स्वर्णगौरी नमः। सिन्दूरं समर्पयामि। ॐ कज्जलं कामिकं दिव्यं कामिनी कामसम्भवं नेत्रयोर्भूषणार्थाय कल्याणे प्रतिगीतां स्वर्णगौरी नमः। कज्जलं समर्पयामि। अक्षदातण्डुला शुभ्रा कुङ्कुमेन विराजिता मया निवेदिता भक्त्या परिग्रहण परमेश्वरी स्वर्णगौरी नमः। अक्षदां समर्पयामि। जाति पुष्पपुन्नागबृन्दारे केतकी चम्पकानि च पुष्पाणि तव पूजार्थं समर्पयामि। सदाशिव स्वर्णगौरी नमः। नाना पुष्पाणि समर्पयामि। केतकी पुष्पकल्लार मालये मल्लिकादिभिः मया विरचिता मालाग्रहाण भवल्भै स्वर्णगौरी नमः। पुष्पमालां समर्पयामि। अङ्गपूजाङ्ग्रे श्रीवरदाय नमः। पादौ पूजयामि। ललिताय नमः। गुल्फौ पूजयामि। शिवाय नमः। जङ्गे पूजयामि। चण्डिकाय नमः। चरणे पूजयामि। श्रिये नमः। उरु पूजयामि। वामदेव नमः। कटिं पूजयामि। कमलवासिने नमः। नाभिं पूजयामि। शर्वाण्ये नमः। हृदयं पूजयामि। लोकमात्रे नमः। उदरं पूजयामि। अपराजितान् नमः। कण्ठं पूजयामि। भक्तप्रियान् मुखं पूजयामि। उमाय नमः। नासिकां पूजयामि। नारसिंहे नमः। नेत्रे पूजयामि। त्रिलोचनान् नमः। श्रोत्रे पूजयामि। नीलकान् नमः। ललाटं पूजयामि। अम्बिकान् नमः। शिरः पूजयामि। स्वर्णगौरी नमः। सर्वाङ्गं पूजयामि। अङ्गपूजाराधनेन भगवान् तत्सत् श्री हरे कृष्णार्पणमस्तु। पत्रपूजां करिष्ये। ॐ मायाय नमः। मालतीपत्रं समर्पयामि। पार्वती नमः। तुलसीपत्रं समर्पयामि। शिवाय नमः। बिल्वपत्रं समर्पयामि। गिरिजाय नमः। अर्कपत्रं समर्पयामि। श्रवणाय नमः। दत्तुरपत्रं समर्पयामि। मेधाय नमः। वेणीपत्रं समर्पयामि। भवानी नमः। चुम्बकपत्रं समर्पयामि। अम्बिकाय नमः। बदरीपत्रं समर्पयामि। उमाय नमः। दाडिमीपत्रं समर्पयामि। विजयाय नमः। अपामार्गपत्रं समर्पयामि। रुद्राण्यै नमः। शमीपत्रं समर्पयामि। लोकमातृ आमलकपत्रं समर्पयामि। कान्ते नमः। विष्णुकान्तिपत्रं समर्पयामि। काళ్ये नमः। दुर्वापत्रं समर्पयामि। दुर्गाय नमः। पारिजातपत्रं समर्पयामि। जगदम्बाय नमः। जयन्तिकापत्रं समर्पयामि। स्वर्णगौरी नमः। नानाविधपत्राणि समर्पयामि। पत्रपूजाराधनेन भगवान् तस्य श्रीकृष्णार्पणमस्तु। पुष्पपूजां करिष्ये। ॐ उमाय नमः। चम्पकपुष्पं समर्पयामि। शिवाय नमः। केतकीपुष्पं समर्पयामि। काళ్ये नमः। पद्मपुष्पं समर्पयामि। अग्रजाय नमः। हल्दीपुष्पं समर्पयामि। गिरिजाय नमः। मल्लिकापुष्पं समर्पयामि। सर्वेश्वरे नमः अशोकपुष्पं समर्पयामि। शर्वाणे नमः पुष्पपुष्पं समर्पयामि। रुद्राणे नागपुष्पं समर्पयामि। अंबिकाय नमः सुगंधि पुष्पं समर्पयामि। ईश्वरे नमः बकलपुष्पं समर्पयामि। भारती नमः कुमरपुष्पं समर्पयामि। गायत्री नमः करवीरपुष्पं समर्पयामि। पार्वती नमः पारिजातपुष्पं समर्पयामि। दुर्गा नमः मंदारपुष्पं समर्पयामि। कौमारे नमः कुन्दपुष्पं समर्पयामि। कात्यायनी नमः सेवन्तिकापुष्पं समर्पयामि। स्वर्णगौरी नमः समस्त पुष्पाणि समर्पयामि। पुष्पपूजाराधनेन भगवान् तस्य श्रीकृष्णार्पणमस्तु। विष्णुप्रियतां प्रीतो भवतु। सर्वेभ्यो देवेभ्यो नमः, सर्वेभ्यो गुरुभ्यो नमः, सर्वेभ्यो ब्राह्मणेभ्यो नमो नमः। तीन पद्धत जातीचे आचम्य प्राणायाम्य ओम श्री केशवाय नमः, ओम श्री नारायणाय नमः, ओम श्री माधवाय नमः, गोविंदाय नमः, विष्णवे नमः, मधुसूदनाय नमः, श्रीकृष्णाय नमः, नमः श्रीधराय नमः, ऋषिकेशाय नमः, पद्मनाभाय नमः, दामोदराय नमः, संकर्षणाय नमः, वासुदेवाय नमः, प्रद्युम्नाय नमः, अनिरुद्धाय नमः, पुरुषोत्तमाय नमः, दोक्षयाय नमः, नरसिंहाय नमः, शिवाय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, हरे नमः, श्रीकृष्णाय नमः। उपास पुनराचम्य उपास तीन पद्धत जातीचे ओम श्री केशवाय नमः, ओम श्री नारायणाय नमः, ओम श्री माधवाय नमः, गोविंदाय नमः, विष्णवे नमः, मधुसूदनाय नमः, त्रिविक्रमाय नमः, वामनाय नमः, श्रीधराय नमः, ऋषिकेशाय नमः, पद्मनाभाय नमः, दामोदराय नमः, संकर्षणाय नमः, वासुदेवाय नमः, प्रद्युम्नाय नमः, अनिरुद्धाय नमः, पुरुषोत्तमाय नमः, दोक्षजाय नमः, नारसिंहाय नमः, अच्युताय नमः, जनार्दनाय नमः, उपेंद्राय नमः, हरे नमः, श्रीकृष्णाय नमः। दोन्ही दोळ उद्या लावून घ्यायचे। आपो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवस्वरं श्रीमन्मध्वाचार्याणां उत्तमरमती निवास कल्याण क्षीराब्धिशायी श्री विष्णुप्रेरणया देवी विष्णुप्रीत्यर्थं प्लवनाम श्रीदक्षिणानि शरदृतौ आश्वीजमासे शुक्लपक्षे तृतीयोपरि चतुर्थ्यामध्ये अद्यवासरः स्थिरवासरयुक्तायां श्री विष्णुप्रेरणया श्री विष्णुप्रीत्यर्थं मम मम यावत् यावत् जीव जीव सौमङ्गल्य सौमङ्गल्य अभिवृद्ध्यर्थं अभिवृद्ध्यर्थं पुत्र पौत्रादि अभीष्ट प्राप्तये श्री श्री स्वर्णगौरी स्वर्णगौरी प्रीत्यर्थं प्रीत्यर्थं वायनपूजां वायनपूजा करिष्ये। उद्दा सोडे। तदङ्गत्वेन दोरपूजां करिष्ये। उपासुद्धा सोडे। त्या वायनाक आनी एक कुंकुम लाय, सिंदूर हें ते बरें एक वायनाक तेंचे कितें आनी दोराक हे लाय। नाक पुशिल्ल्यान काणूक देवमास म्हण लेखला तशें त्या मागीर एडिट करपी तशें जावन न्हू खंय तशें बरें ना। म्हगेले गुगल पे नंबर। ओम अर्चत प्रार्चत प्रियमेधा स्वर्चत अर्चन्त पुत्रता दृष्णुवर्चत गन्धद्वारान्दुरादर्शा नित्यपुष्टाङ्गरेषिणीम् ईश्वरीं सर्वभूतानां तामिहोपवे श्रियम्। ओम नाव तशी ते सांग आणि दोरार घालता येता। ओम महागौरी नमः, महागौरी आवाहयामि। कात्यायनी नमः, कात्यायनी आवाहयामि। कौमारी नमः, कौमारीम् आवाहयामि। भद्राय नमः, भद्राम् आवाहयामि। अंबिकाय नमः, अंबिकाम् आवाहयामि। मातृकाय नमः, मातृकाम् आवाहयामि। मंगलदेवताय नमः, मंगलदेवताम् आवाहयामि। राकेन्द्रवदनाय नमः, राकेन्द्रवदनाम् आवाहयामि। चंद्रशेखर पत्नी नमः, चंद्रशेखर पत्नीम् आवाहयामि। विश्वेश्वर प्रियाय नमः, विश्वेश्वर प्रियाम् आवाहयामि। दाक्षायिण्ये नमः, दाक्षायिणीम् आवाहयामि। कृष्णवेण्ये नमः, कृष्णवेणीम् आवाहयामि। भवान्ये नमः, भवानीम् आवाहयामि। लोललोचनाय नमः, लोललोचनाम् आवाहयामि। मेनकात्मजाय नमः, मेनकात्मजाम् आवाहयामि। स्वर्णगौरी नमः, स्वर्णगौरीम् आवाहयामि। आवाहित दूरदेवताभ्यो नमः। ध्यानं समर्पयामि, आवाहनं समर्पयामि, आसनं समर्पयामि, पाद्यं समर्पयामि, अर्घ्यं समर्पयामि, आचमनं समर्पयामि, स्नानं समर्पयामि, वस्त्रं समर्पयामि, उपवीतं समर्पयामि, गन्धं समर्पयामि, पत्रं समर्पयामि, पुष्पं समर्पयामि, धूपम् आग्रापयामि, दीपं दर्शयामि, नैवेद्यं समर्पयामि, ताम्बूलं समर्पयामि। ॐ यशस्करं बलवन्तं सपुत्रं कविवराजाधिपतिर्बभूव संकीर्णनागासपतिर्नराणां सुमङ्गल्यं सततं दीर्घमायुः। मन्त्रपुष्पान् समर्पयामि। तत्र फूल आता करोमि यद्य सकलं नारायणाय समर्पयति। दोरपूजाराधनेन भगवान् ताजेर दवर कृष्णार्पणमस्तु। अस्ति पावडर। हां, उदबत्ती जगांच्या नैवेद्याचे अगरबत्ती। गंधावती गंधावती। ते पंगत जायते तर मागच्या पळय.